प्रधानदस्वा कहस्वन्यो अभिमादिमस्मे रुजन् रुनन् प्रमुरनन् प्रेहिशत्रूनो युग्रन्थे पाजो नन्वारुरुद्रे वसीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवेलितो विषं विषंयुतजे संधिजाति अकृत्तरुक्त्वया रिजा वयन्दोषमोषयाय कृन्मयाय कन्महे ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयं च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इंद्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारया अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इंद्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इंद्रयेण मदीधरतु ध्रुवदेवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्तां त्वामिहोपक्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायात्तरायास्य वाक्या अलक्ष्मीः उपैतुमां देवसखकीर्तिश्च मणिनाथः प्रातर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहो अभूतिमसवृद्धिं च सर्वान् निर्नुदवे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टान् నందమూరి తారక రామారావు ట్రస్ట్ భవన శంకుస్థాపన మహోత్సవ శుభకర్మణి సంభవత్యపి మంత్రలోపే తంత్రలోపే క్రియాలోపే భక్తిలోపే శక్తిలోపే శతమానం భవతి शताय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति శ్రీకాంతాయ कल्याणनिधरेद्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् శుభగం శుభం